श्री महालक्ष्मी श्रीमहालक्ष्मी अष्टकं नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी देवि महालक्ष्मीनमोस्तुते सिद्धि बुद्धि प्रदे दी मुक्ति प्रदाय मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते आध्यरिते देवी आद्यशक्ति महेश्वरी योगज संभूते महालक्ष्मी नमोस्तुते स्थूल महारौत्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते पद्मासन स्थिते देवी पर परमेशी जगन्मातर महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्म्यष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते महा, नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वदुखा हरे देवी दे महालक्ष्मी सिद्धि बुद्धि प्रदे देवी मुक्ति प्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्े अध्यंतरहिते देवी आद्यशक्ति महेश्वरी योगज योगसूते महालक्ष्मी नमोस्तुते स्थूल महारौत्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्े पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्म्यष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे श्रीपीठेसूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मी महालक्ष्मीनमोस्तुते नमस्ते सर्व पाप हरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे प्रदे देवी दे सिद्धिप्रदेदे मुक्ति प्रदाय मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते नमस्तुते देवी दे आद्यशक्ति महेश्वरी संभूते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्मे महापाप महापापहरे देवी महालक्ष्मीनमस्तुते पद्मासनस्थिते देवी पर ब्रह्मस्वरू पर जगन्मातर्माल्मीन नमस्तुते श्वेतांबरधरे देवी नाभूषिते जगस्थिते महालक्ष्मी नमोस्तुते श्री श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोस्तुते दे आध्यन्तरहिते देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते दे, महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोस्तुते दे। पद्मासनस्थिते देवि परमेशी जगन्मातर महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते अष्टकम् श्रीगणेशाय श्री न महा इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मी महालक्ष्मीनमोस्तुते नमस्ते, नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी महालक्ष्मी महालक्ष्मीनमोस्तुते महालक्ष्मी सिद्धि बुद्धि प्रदे देवी प्रदेदे मुक्ति प्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते अध्यंतरहिते देवी आद्यशक्ति महेश्वरी योगज योगसूते महालक्ष्मी नमोस्तुते स्थूल महारौत्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठेसूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते सर्व पाप हरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे देवी महालक्ष्मी नमोस्तुते सिद्धि बुद्धि प्रदे देवी दे मुक्ति प्रदाय मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते आध्यंतरिते देवी दे आद्यशक्ति महेश्वरी योगज योगसूते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्मे महापाप महा हरे देवी महालक्ष्मीनमोस्तुते पदमासन स्थिते देवी पर ब्रह्मस्वरू पर जगन्मातर्माल्मीन नमस्त श्वेतांबरधरे देवी नाभूषिते जगस्थिते महालक्ष्मी नमोस्तुते श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोऽस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी महालक्ष्मी महालक्ष्मीनमोस्तुते सिद्धि बुद्धि प्रदे दी मुक्ति प्रदाय मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते आध्यरिते देवी आद्यशक्ति महेश्वरी योगज योग संभूते महालक्ष्मी नमोस्तुते स्थूल महारौत्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते दे। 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 पद्मासन स्थिते देवी पर परमेशी जगन्मातर महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्म्यष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते महा, नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते हरे देवी महालक्ष्मी सिद्धि बुद्धि प्रदे देवी मुक्ति प्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्े अध्यंतरहिते देवी आद्यशक्ति महेश्वरी योगज योगसूते महालक्ष्मी नमोस्तुते स्थूल महारौत्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्त पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्री श्रीमहालक्ष्म्यष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठेसूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी महालक्ष्मी महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी देवि महालक्ष्मीनमोस्तुते अद्यन्तरहिते देवि आद्यशक्तिमहेश्वरि संभूते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्मे महापाप महापापहरे देवी महालक्ष्मीनमस्तुते पद्मासन स्थिते देवी पर ब्रह्मस्वरूपिणी परिजगन्मातर्माल्मीन नमस्तुते श्वेतांबरधरे देवी नाभूषिते जगस्थिते महालक्ष्मी नमोस्तुते श्री श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते अध्यंतरहिते देवी आध्यन्तरहिते देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते दे, महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवि परमेशी जगन्मातर महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते अष्टकम् श्रीगणेशाय नमहा इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी महालक्ष्मी महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी देवि महालक्ष्मीनमोस्तुते आध्यन्तरहिते देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्म्यष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठेसूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे सिद्धि बुद्धि प्रदे देवी प्रदेदे मुक्ति प्रदाय मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते देवी आद्य आद्यशक्ति महेश्वरी योग महालक्ष्मी नमोस्तुते स्थूल सूक्ष्मे महापाप महापापहरे देवी महालक्ष्मीन पद्मासनस्थिते पदमासन स्थिते देवी पर जगन्मातर महालक्ष्मी नमोस्तुते मोस्ते श्वेतांबरधरे देवी नाभूषिते जगस्थिते महालक्ष्मी नमोस्तुते श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय न महा इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोस्तुते दे आध्यन्तरहिते देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते महालक्ष्मीनमोस्तुते महाशक्ति महा महाशक्तिमहोदरे महापापहरे देवी देवि महालक्ष्मीनमोस्तुते पद्मासनस्थिते दे परमेशी जगन्मातर महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते अष्टकम् श्रीमहालक्ष्म्यष्टकं श्रीगणेशायनमहा इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे श्रीपीठेसूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोऽस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वे सर्वरदेदुष्टभयकुख हरे देवी महालक्ष्मी नमोस्तुते सिद्धि बुद्धि प्रदे देवी प्रदेदे मुक्ति प्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते आध्यंतरिते दे देवी आद्यशक्ति महेश्वरी योगज संभूते महालक्ष्मी नमोस्तुते स्थूल महारौत्रे महाशक्ति महोदरे हरे देवी महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे श्रीपीठेऽसूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते सर्व पाप हरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे सिद्धि बुद्धि प्रदे देवी प्रदेदे मुक्ति प्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमस्त आध्यंतरिते देवी आद्यशक्ति महेश्वरी योगज योग महालक्ष्मी नमोस्तुते स्थूल सूक्ष्मे महापाप महापापहरे देवी महालक्ष्मी पद्मासन पद्मासनस्थिते देवी दे पर ब्रह्मस्वरू जगन्मातर महालक्ष्मी नमोस्तुते श्वेतांबरधरे देवी दे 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 नाभूषिते जगस्थिते महालक्ष्मी नमोस्तुते श्री श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोऽस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोऽस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी देवि महालक्ष्मीनमोऽस्तुते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोस्तुते अद्यन्तरहिते देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते अष्टकम् श्रीगणेशाय नमहा इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते महालक्ष्मी महा, नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी महालक्ष्मी देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी देवि महालक्ष्मीनमोस्तुते आध्यन्तरहिते देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मीनमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्म्यष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठेसूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते भयंकरी गरुारूढ़ हरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे बुद्धि प्रदे देवी प्रदेदे मुक्ति प्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते देवी आद्य आद्यशक्ति महेश्वरी योग महालक्ष्मी नमोस्तुते स्थूल सूक्ष्मे महापाप महापापहरे देवी महालक्ष्मीन पद्मासनस्थिते पदमासन स्थिते देवी पर जगन्मातर महालक्ष्मी नमोस्तुते श्वेतांबर श्वेतांबरधरे देवी नाभूषिते जगस्थिते महालक्ष्मी नमोस्तुते श्रीमहालक्ष्मी अष्टकं श्रीगणेशाय न महा इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी देवि महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मीनमोस्तुते आध्यन्तरहिते दे देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी महालक्ष्मीनमोस्तुते पद्मासनस्थिते दे देवि परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातर्महालक्ष्मीनमोस्तुते अष्टकम् श्रीगणेशाय नमहा इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठे सूरपूजिते शङ्खचक्रकथाहस्ते महालक्ष्मीनमोस्तुते महालक्ष्मी महा, नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवी महालक्ष्मीनमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी महालक्ष्मी देवि महालक्ष्मीनमोस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी देवि महालक्ष्मीनमोऽस्तुते आध्यन्तरहिते देवि आद्यशक्तिमहेश्वरि योगजयोगसम्भूते महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौत्रे महाशक्तिमहोदरे महापापहरे देवी देवि महालक्ष्मीनमोस्तुते पद्मासनस्थिते परमेशी परब्रह्मस्वरूपिणि परमेशि जगन्मातर्महालक्ष्मीनमोस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर्महालक्ष्मीनमोस्तुते श्रीमहालक्ष्म्यष्टकं श्रीगणेशाय नमः इन्द्र उवाच नमस्तेऽस्तु महामाये श्रीपीठेसूरपूजिते शंखचक्रकता हस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुारूढ़ कौलासूर हरे देवी महालक्ष्मी नमोस्तुते दे, देवी महालक्ष्मी नमोस्तुते सिद्धि बुद्धि प्रदे दी मुक्ति प्रदाय मंत्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते आध्यंतरिते देवी आद्यशक्ति महेश्वरी योगज महालक्ष्मी नमोस्तुते स्थूल सूक्ष्मे महापाप महा महापापहरे देवी महालक्ष्मीनमस्तुते पद्मासनस्थिते देवी पर ब्रह्मस्वरूपिणी परिजगन्मातर्माल्मीन नमस्तुते श्वेतांबरधरे देवी नाभूषिते दे। जगस्थिते महालक्ष्मी नमोस्तुते महालक्ष्मी अष्टकस्तोत्रं यः पठे भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा वरदाशुभा इतीन्द्रकृतः श्रीमहालक्ष्मी अष्टकस्तवः सम्पूर्णः